अथ 32:ध्यायः। कपिल उवाच अथ यो गृहमेधीयान् धर्मानेवावसन् गृहे काममर्थं च धर्मान् स्वान् दोग्धिभूयः पिपर्तितान् स चापि भगवद्धर्मात् काममूढः पराङ्मुखः यजते क्रतुभिर्देवान् पितॄंश्च श्रद्धयान्वितः तच्छ्रद्धयाक्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपः पुनरेष्यति यदा चाहीन्द्रशय्यायां शेतेऽनन्तासनो हरिः तदा लोकालयं यान्ति त एते गृहमेधिनां ये स्वधर्मान्न दुह्यन्ति धीराः कामार्थहेतवे निस्सङ्गा न्यस्तकर्माणः प्रशान्ताः शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ते यान्ति पुरुषं विश्वतो मुखं परावरेशं प्रकृतिमस्योत्पत्त्यन्तभावनं द्विपरार्धावसाने यः प्रलयो ब्रह्मणस्तु ते तावदध्यासते लोकं परस्य परचिन्तकाः क्ष्माम्भो नलानिलवियन्मन इन्द्रियार्थभूतादिभिः परिवृतं प्रतिसञ्जिहीर्षुः अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभूः एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्मप्रधानमुपयान्त्यगताभिमानाः अथ तं सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनी आद्यस्थिरचराणां यो वेदगर्भः सहर्षिभिः योगेश्वरैः कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं ससंसृत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ठ्यं च तेऽपि धर्मविनिर्मितं निषेव्य पुनरायान्ति गुणव्यतिकरे सति ये त्विहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः रजसा कुण्ठमनसः कामात्मानो जितेन्द्रियाः पितॄन् यजन्त्यनुदिनं गृहेष्वभिरताशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथनीयोरुविक्रमस्य मधुद्विषः नूनं दैवेन विहता ये चाच्युतकथासुधां हित्वा शृण्वन्त्य सद्गाथाः पुरीशमिव विड्भुजः दक्षिणेन पथार्यमणः पितृलोकं व्रजन्ति ते प्रजामनुप्रजायन्ते श्मशानान्तक्रियाकृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पतन्ति विवशा देवैः सद्यो विभ्रंशितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्ठिनं तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजं वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनं यदास्य चित्तमर्थेषु समेष्विन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियमप्रियमित्युत सतदैवात्मनात्मानं निस्सङ्गं समदर्शनं हेयोपादेयरहितमारूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैर्भगवानेक ईयते एतावानेव योगेन समग्रेणेह योगिनः युज्यतेऽभिमतो ह्यर्थो यदसङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनैरिन्द्रियैर्ब्रह्मनिर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणा यथा महानहं रूपस्त्रिवृत्पञ्चविधः स्वराट् एकादशविधस्तस्य वपुरण्डं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गो विरक्त्या परिपश्यति इत्येतत्कथितं गुर्विज्ञानं तद्ब्रह्मदर्शनं येनानुबुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्थो भगवच्छब्दलक्षणः यथेन्द्रियैः पृथग्द्वारैरर्थो बहुगुणाश्रयः एको नानेयते तद्वद्भगवान् शास्त्रवर्त्मभिः क्रियया क्रतुभिर्दानैस्तपस्वाध्यायमर्शनैः
आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेणोभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च ईयते भगवानेभिः सगुणो निर्गुणः स्वदृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधं कालस्य चाव्यक्तगतेर्योऽन्तर्धावति जन्तुषु जीवस्य संसृतिर्बह्वीरविद्या कर्मनिर्मिताः या स्वङ्गप्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदिशन्नाविनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदिशेन्न गृहारूढचेतसे न भक्ताय च मे जातु न मद्भक्तद्विषामपि श्रद्धानाय भक्ताय विनीतायानसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय दीयतां निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः य इदं शृणुयादम्ब श्रद्धया पुरुषः सकृत् यो वाभिधत्ते मच्चित्तः स ह्येति पदवीं च मे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये 32 अध्यायः।